ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ತುಂಬಾ ವಿಶೇಷ ಯೋಗಗಳು ಗುರುವಾರದ ದಿನ ಬಂದಿದೆ. ಆ ಯೋಗಗಳ ಹೆಸರು ಪ್ರೀತಿ ಯೋಗ ಮತ್ತು ಆಯುಷ್ಮಾನ್ ಯೋಗ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಸರ್ವಗುರು ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗ್ತದೆ, ರೋಗಮುಕ್ತ ಜೀವನ ದೊರೆಯುತ್ತದೆ, ಧನ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ಗ್ರಹ ಬಾಧೆ ದೂರವಾಗ್ತದೆ, ಮನೆಯಲ್ಲಿ ಅನಾವಶ್ಯಕ ಜಗಳಗಳು ಉಂಟಾಗುವುದಿಲ್ಲ, ಸರಿಯಾದ ದಾರಿಯಲ್ಲಿ ನಡೆಯುವ ಪ್ರೇರಣೆ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಯಾವುದೇ ರೀತಿಯ ತೊಂದರೆ ಇದ್ದರೂ ಅದು ದೂರವಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಹರಿದ್ರಾ ಗಣಪತಿಯಲ್ಲಿ ಹರಿದ್ರಾ ಯಾವ ಬಣ್ಣ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಸಿ ಹಳದಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಚಂದ್ರಶೇಖರ್ ಎಲ್. ಚಂದ್ರಶೇಖರ್ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ? ಎ ಚೈತ್ರ ಮಾಸ, ಬಿ ಫಾಲ್ಗುಣ ಮಾಸ, ಸಿ ಆಷಾಢ ಮಾಸ, ಡಿ ಮಾರ್ಗಶೀರ್ಷ ಮಾಸ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸರ್ವಗುರು ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗುರವೇ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्धिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं। मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे। ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवाः सर्वमेतद्दिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्।